ध्यानम यामेन चाभवन्। देवासो नमोद्युतं पूर्णमं दशतं पुरा महिषेश्वराणामधिपे देवानां च पुरन्दरे तत्र सुरे महावीर्देवसेना पराजिता महिषेश्वराणां देवानुद्रवशासुरा तदा पराजिता देवा पद्मयोनि प्रजापतिं पुरस्कृत गदासुते श्रीकृतचोदामृतं तयोसमं महिषासुरचेषितं त्रिजागतया देवा विवविस्तरं सूर्य भैया दूसरे अध्याय का फिर से शुरू कीजिए। महावीर देव से प्रजापति सकलां देवान्द्रो महिषासुरा इद प्रणिता देवा पद्मयोनि प्रजापति पुरस्कृत दासद्रत्यस्य यथावृतं दयो सदलं महिषासुरचरितं कृतजगति देवा विवस्तरं सूर्येन्द्र सर्वे देवदेवगणा विचरन्ति यदा मर्दा महिषे उदरात्मनाथं समय अन्येषां चैव देवानां शक्रादीनां शरीरकृतं सोमादितं समागच्छन्ति तेषां कुलं कुटं जातमे भगवतं ददृशतु रासदरे त्रिशादिगन्धं अदलं तत् तेज सर्वदेव शरीरं आदेशां च देवानां धर्मदेशां शिव तत्समदेवानां तिजरा समभावं लोकमतं ब्राह्मणं वशक्ता शुलं शुलं मिश्रित बुद्धि विनायकधरि शकलं तत्मान कृष्ण सुचकृता ब्रह्मोचमारण अशेष शिवदासन मार्दुवान जाव बाण मणिदेशुले बाण जमेंद्र समुद्र पुलिशा अपराधम तदुत्ते सराचो घंटा मेरा फिर गया गलदंडन जन पार्श्वम जब दो प्रजापति चाचमाना मदु ब्रह्मगवणन जमस्तरो मगोवेशन जस्मि दिवाकर सकल तत्मान घटम तदचर्चनेव क्षीरोदचामर भार वशितामरेश्वर वणता दिव्यं पुण्यकल्याणि च भारतसंता श्रवणि गैव सर्वाशुन पुरो तदुपद ग्रैव्य मृदवान गणकुलेन्दनि समस्त सुमलिषु च विश्वकर्मा तदौदस्यै वर्षं जाते निर्मलम् वस्त्राण्येकरूपाणि तथा भेदसर्वं बालं शशाब्रम् आददजलदस्य पङ्कजमशाधीशोभनमम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सूर्य पानपात्रं धनाधिपः शेषस्य सर्वनागसमानिभूषणं नागारामृतवतस्य दत्ते पृथिवीमिमाम् अन्यैरपि ईश्वरदेवी भूषणैरायुधैस्तथा सम्मानिता। निनादोजैसाढासमहोर्महो तस्यानादेन घोरेण कृत्स्नमामृतं नमामदादिमहता प्रतिशब्दमानो जुजुसकला लोकासमरजगभ्यश्चालवर्धराजेरु सकला च महीन्द्र जयति देवा च मुदतामस सिंहायिनी तुष्टगोर्मुनियच्चैनं शक्तिनं प्रातमुदय दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमरार्यातनदाखिल सन्न्यासे समोदरधायिताग्यमेतति क्रोधादा भाष्यमेषासुरः अव्यधावदतं शब्दयमशेषे दिशा पादाक्रान्त्यानदेव किरीटोलिकदाम्बरां शोभिताजेन पातालं देवमृजां विश्रेणितां दिशोभुस्य अवसरेण समर्थां शस्त्रां युद्धं दया दिवसोदिशां शस्त्रास्ते बन्धामुदे रातिपतिगन्धं महिषासुरसेनानि शिशुराविकमासविदेशां रस्यानि रथानां विदे षड्भिर्प्रकाश देव्या खड्गे वर्षभट्टजै केचिजिभूषति केशवसन्तपतिकरपराजसमुदवशगणदेवदेवस्थानि शस्त्राणात्राणि चण्डिका नीलिभ्येन निषद्रवर्षेण देवी सर्वसर्वेश्वरी सोऽपि गुरुदत्तरो देवी वाक्यचरासुरसैन्येषु निश्वासनमोचयासु सत्या सर्वभूता गणाशत सदृशा एक भाव चरण किसी देवता दार्जन विधान से सुविधा जा परे तत्र तत्र सदा पदा जन से लोक सुदे बाण दर्शि भाषण दे मासा पाद रत्ना कशो सुंदरागम सा भवत तत्र द्रव समागम विदो महानंद सरस्वती गुरु शास्त्र से स्वामी सर्वजन जन माधव सर्वनामिका निन्ने क्षण रा पंचवल मास महा नौतम सिंधु केसरा शरीर भव रागण अवसर जन देव गणेश तेज कृतम मास देव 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 ओम ध्यानम् ओम भानुसहस्रकान्तिमरणं क्षौमां शिरोमालिकां रक्ताल्पयोधरां चिक्षेप श्वासन। ततो त्रैलोक्यं ऋषिरुवाच अर्धनिष्कान्त एवासौ युध्यमानो महासुरः शङ्खं चक्रं कृपालं दृशिकमभिगणैरुवन्ते सिंहस्कन्धादिरूढां त्रिवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाभ्यां त्रिदशपरिवृतां तेजसा पूरयन्तीं शिवाच शक्रादयः सुरगणा निहिते वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या दुष्टो प्रणतिन प्रशिरोधरांसा वाग्भेदहर्षबुरगोरमचारुदेह देव्या यया ददमिदं जगदात्मशक्त्या निःशेषदेवगणशाक्यसमूहमूर्त्या तामम्बिकामखिल देवमहर्षि पूजा भाग्यानतामविदधातु शुभानि सवनम् प्रभावमधुरं भगवानन्दो ब्रह्माराजनैव तुमलं बलं च चण्डिका किल जगत्परिपालनाय नाशाय च शुभभयसमतिं भवनेषु लक्ष्मी पापात्मनां हृदयां हृदयेषु बुद्धिः श्रद्धा सदाङ्गुलजल प्रभवस्य लज्जां तां तां किं वर्णयाम तव रूपमचिन्तमेतत् किं चादिवीरमसुरक्षयकारि भूरि वेषु चरितानि तव भूतानि सर्वेषु देवसुरदेवगणादिकेषु समस्त जगतां त्रिगुणां विदोषैर्न ज्ञायसे हरिहरादिभिरप्यपारान् सर्वाशया किलमिदं जगदंशभूता मा व्याकृताय दर्शनेन राधं दासमभवे व्यर्थारितादिमगुणसवयमस्तामस्माकं शूलेन वायुना देवायुना चापकटकं ऋषिरुवाच घण्टाशूलयलानिशङ्कमुसले चक्रान्दनो सायकं हस्ता शीतांशुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगता माधारभूतामः पूर्वामन्द्रसरस्वती मनुभजे शुम्भादिजयितदिनिम्। ओम क्लीं नमो देवे दयारूपेण संस्थिता तदा दिनेषु सेविता करोतु सान शुभे दुरीश्वरी शुभानि भद्राणि विहन्तु जमन यासां व्रतं ज्योतिति दैतापितै रस्माभिरीशा च सुरै नमस्ते या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भवति प्रबोधे सुमनोहरं तलचण्डमुण्डचभृतुशुंशुम्भयोः ताम्यं सुमनोहरं भासयन्ति हिमाचल। निशम्येते वजशुभासदा चण्डमुण्डयो प्रेषयामास Shri Durga ध्यानम ओम बंधुकरञ्जनिभं रुचिराक्षमाला पाशाङ्कुशौ वरदां निजबाहुदण्डैः विभ्राणमेन्द्रशकला भरणं त्रिनेत्र वरदामि केशमनिशं वपुराश्रयामि। ओम राजोवाच विचित्रमिदमाख्यातं भगवन्वदामदेवचरितमाहात्म्यं यद्विदासं भूयसे चानां शोधोद्विजयवादे चकाशुपैर्गर्भसम्पञ्चादिगोपनः ऋषिर्वाचकारगोत्रप्रतिविजनिपाते सम्भाषणं हन्यमानं महासेन विलोक्यामशमोधमं वेदावनिशम्पदमुखे सुरसेनया कृतान्तदेवायुजगमामि भूतेषु परिवृतः निहन्तुं चण्डिका गोपालकृता ततो युधमसीव ततो युधमदेवासि गोपाल। खंडम खंडम च चरिकणे वैष्णवे धार्मिकता वैष्णवे कसाय मुक्तिनंदा भरे जीवन सुरा ये महाभुजिता सबगाय शुद्धिकारि ओम सदि मार्गण सावण मुक्ति वादे विष्णु भोजो राम नाम वसुदेव दुर्गार्पणमस्तु ध्यानम ओम तप्तये रुचिराम रविचंद्र वहने त्वां धनुषरयतां कुशपाशशूलं रम्यैर्भुजै दृष्ट्वा भ्रातरं प्राणसंविदं हरिमानं बलं चैव परमेश्वरी बभंज देवी महात्म्य शुभमोचो राम दशमोस्पति दुर्गार्पणमस्तु ध्यानम ओम बालरविद्युते बिन्दु किरीटां तुङ्गकुजानयनत्रय युक्तां स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेशम्। ओम ऋषिरुवाच दिव्यादि तत्र महासुरेन्द्रे सेन्द्रासुरागणपुरोगमस्तां देवी प्रपन्नाति हरे प्रसीद जगदखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगदस्त्वमेका मयि स्वरूपेण यतस्थितासि अपां स्वरूप स्थित्या त्वयैत दाप्यायते कृत्स्नमनन्यगिरि। त्वं वैष्णवी शक्तिरानन्दवीर्या विश्वस्य बीजं परमासि माया समोहितं देवी सर्वस्तामेतत् त्वं मे प्रसन्ना भुवि मुक्तिहेतुम्। विद्या समस्तास्तव देवी वेदा स्त्रिया समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयैतत् काते स्तुतिस्तव जय देवी वरदाहं भविष्यति तदा त्रिविधमधपादं नमानं शमये मम शावमेव च महापूजा क्रियते ऋषिरुवाच। स्वजनेन च सन्तकृतिषु शूलं। किं स्वाहा। शुभान। मामेव किं ते। दुर्गार्पणमस्तु ध्यानम्। ॐ ध्यायेयं पीठशुरवृतं शृणोतिं श्यामलां जस्तिकालिं सर्वजगधरां वल्लकीं वादयन्तीं ध्यानं करुणां करुणां ओम मंदोककाञ्चनवज्राक्षमालां पाशाङ्कुशवरदां निजबाहुं ओम देवी विश्वादिहरणे त्रैलोक्यवासी नामिने लोकानां वरदा भव। देवी उवाच भर्तां स्वर्गणाभिवर्यमनुसेचत तं हृदं यच्छामि जगतामुपकारकं। देवावूचुः सर्वदावर्ष्मणं त्रैलोक्य सकलश्रेयतया कार्यमस्मद्वैरिविनाशनं। देवी उवाच वैकसुन्दरी प्राप्यशंशमियुगे शुम्भं शुम्भं महासुरौ नन्दगोगृहे जातशुद्धकरसम्भ तदस्वनाशेषविद्याचनिवासपृथ्वीतले महासुरानुग्रहं भविष्यन्ति दाढिमे कुसुमोपमा तदावधि दसर्गमतुजमानवधुवन्यवहारिष्यन्ति तथोरक्तन्ति तदा दुर्गा देवी विख्यातं धर्मेण भविष्यति। पुनश्चमिदा भीमं रूपं कृत्वा हिमाचले सर्वे श्रोत्यानामूर्तयः भीमा देवी विख्यातं धर्मेण भविष्यति महाभारतं करिष्यति। तदा राम राम कृत्वा संकटपदं त्रिलोकर्थाविदिशामि महासुरं इदमिदा तदा तदा ओम भीषणां कन्या दुर्गां त्रिनेत्रां भजे। ओम देवशिवमयि नाशं च महिषासुरघातनं नीतिशन्ति तद्वत् वदं शोणिशम्पयोः भविष्यति न तारकं च योगः कदाचित् भविष्यति तस्मान् धर्मोहात्म्य पठितव्यं असमाहितैः श्रोतुर्दा परशुस्तरं खलु श्रीशान्तमामानि समुद्भवान् तत्र पूजामि ओम ओम नमः शनिकाय नमः शनिकाय नमः शनिकाय नमः शनिकाय नमः शनिकाय नमः।